नमो नमः। मम नाम कृष्णा अस्ति। अद्य दिने अहं त्वां सौरमण्डलविषये कथयति। सूर्य एक तेजोमयी पदार्थः अस्ति। सूर्य गोलकारः अस्ति। प्रकाशित्वा भवति ते तारा इति कथयति। तेषु सूर्यः प्रमुखः अस्ति। सौरमण्डले अष्टग्रहाः सन्ति इति कमलेन बुध, शुक्र, पृथ्वी, शनि, अरुण, वरुण इति ग्रहाः परिभ्रमति। प्रत्येकस्य उपग्रहाः सन्ति। चन्द्रः पृथिव्यै उपग्रहः अस्ति। एतत् बुध, एतत् शनि, एतत् गुरु, एतत् पृथ्वी, एतत् अरुण, एतत् वरुण इति ग्रहाः परिभ्रमति। આ સૌરમંડળ છે। સૌરમંડળ ખૂબ વિશાળ છે। સૌરમંડળમાં કેટલા બધા ગ્રહો હોય છે, જેમ કે સૂર્ય, બુધ, પૃથ્વી, મંગળ, નેપચ્યુન, યુરેનસ વગેરે વગેરે। સૌરમંડળમાં બધા ગ્રહોને ઉપગ્રહ હોય છે। સૌરમંડળમાં તારા પણ હોય છે। સૌરમંડળ ખૂબ વિશાળ હોય છે। અસ્તુ।